केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठस्य शृंगेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्याय पाठः ध्वनिपाठः। या सृष्टिस्रष्टुराद्या वहति विधिभूतं या हविर्या च होत्री ये द्वे कालं विधत्तः श्रीशेषणा या स्थिता व्याप्य विश्वं या माहुः सर्वबीजप्रकृतिरिकेया प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नस्तनभिरवतोस्ताभिरष्टाभिरीशः। वैखानसादयः आश्रम प्रदेशः अयं समीपे एव आश्रमो वर्तते। अतः यदि कार्यातिपातः न वर्तते तर्हि आश्रमं प्रविश्य सत्कारः प्राप्तव्यः। किञ्च आश्रमे तपः कथं प्रवर्तते इति भवता निरीक्षा कर्तव्या, अवलोकनीयम् इति उक्तवन्तः। तदनुसृत्य राजा दुष्यन्तः आश्रमं प्रति समागच्छति। तस्मिन् राजनि आश्रमप्रदेशं प्रति आगच्छति सति सः आश्रमं परितः विद्यमान वातावरणम् आश्रमवातावरणं दृष्ट्वैव जानाति अयम् आश्रमप्रदेशः। निवाराः शुकगर्भकोटरमुखभ्रष्टाः इति तत्रत्य चिह्नानि अवलोकयन् आश्रमप्रदेशः अयम् इति जानाति। अतः सः तपोवननिवासिनाम् उपरोधो मा भूत् एतावत्येव रथं स्थापय यावदवतरामि इति सूतं प्रति अवोचत्। इतोपि अग्रे रथेन वयं गच्छामः। आश्रमप्रदेशवासिनां तपोधनानां विघ्नः स्यात्। ते ध्यानस्थाः भवन्ति, तपसि निरताः भवन्ति। तत्र नीरवता अपेक्षते। यदि रथः शब्दं कुर्वन् गच्छति तर्हि तेषां नीरवतायाः भङ्गः, तेन तपोभङ्गः। तादृश तपोभङ्गस्य कारणं वयं स्याम। तदर्थम् अत्रैव तपोभङ्गः यथा मा भूत् तथा अत्रैव रथं स्थापय इति सूतं सूचयति। सूतः धृताः प्रग्रहाः। यदा राजा कथयति तदा एव सः प्रग्रहान् निगृह्णाति। प्रग्रहाः अश्वरज्जवः। अश्वरज्जूः गृह्णाति। अश्वरज्जुग्रहणेन किं भवति? रथः तत्रैव तिष्ठति। प्रग्रहाः धृताः अवतरतु आयुष्मान्। आयुष्मान् अवतरतु। राजा भवान् अत्र अवतरणं करोतु। राजा अवतीर्य सूत विनीतवेषेण प्रवेष्टव्यानि तपोवनानि नाम। अंडर्लैन्। विनीष्टवेषेण प्रवेष्टव्यानि तपोवनानि नाम। तपोवनानि इत्युक्ते विनीतवेषेण प्रवेष्टव्यानि भवन्ति। तपोवनं प्रति कथं गन्तव्यं? विनीतवेषं धृत्वा गन्तव्यं। विनीतवेषः नाम विनीतवेषः इत्युक्ते विनीतवेषः इत्युक्ते सामान्यवेषः। सामान्यवेषः सरलवेषः। सरलवेषः। सरलत्वं नाम आभरणादिराहित्यम्, अलङ्कारादिराहित्यं, तादृशः सामान्यः वेषः। तदेव सरलत्वम् इत्युच्यते। वेषे सरलत्वम् इत्युक्ते अलङ्कारादिराहित्यम्, आभरणादिराहित्यं। राजा सालङ्कारः प्रविष्टः। राजा खलु किरीटादिकं धृत्वा समागतः अस्ति। सः कथयति तपोवनं प्रति कथं गन्तव्यम् इति चेत् उपदेशः अस्ति। प्राचीनानाम् उपदेशः अस्ति। तत्र विनीतवेषेण गन्तव्यम्।
तपोवनानि विनीतवेषेण प्रवेष्टव्यानि भवन्ति अस्माभिः। अतः अत्र किरीटम् आभरणं नापेक्षते इति कृत्वा सः किं करोति, इदं तावत् गृह्यताम्, स्वीयं सूतस्य आभरणानि धनुश्च उपनीय अर्पयति, सूतस्य हस्ते अर्पयति, आभरणानि धनुः अपि नापेक्षते। आश्रमं प्रति तपोवनं प्रति प्रवेष्टुं गन्तुं हस्ते धनुः नापेक्षते। सः सर्वोऽपि राज्ञः क्षत्रियत्वद्योतकः अहङ्कारसूचकः भवति। तत्र अविनयप्रदर्शनं भवति। धनुषः ग्रहणेन किरीटस्य धारणेन राज्ञः क्षत्रियत्वद्योतनद्वारा अहङ्कारः एव प्रकटितः भवति। निरहङ्कारता एव विनयशीलः विनयः इति उच्यते। निरहङ्कारभावः एव विनयः इति उच्यते। विनीतवेषेण प्रवेष्टव्यानि तपोवनानि इत्युक्तं। तत् विनीतत्वं कथमायाति, धनुषः आभरणानाञ्च त्यागेन। अतः आभरणं पुनः धनुः सः तस्य सूतस्य हस्ते ददाति। सूत यावदाश्रमवासिनः प्रत्यवेक्ष्य अहम् उपावर्ते तावत् आर्द्रपृष्ठाः क्रियन्तां वाचिनः। यावत् आश्रमवासिनः प्रत्यवेक्ष्य, आश्रमे विद्यमानान् तपोधनान् दृष्ट्वा, आश्रमवासिनः आश्रमे विद्यमानान् तपोधनान् प्रत्यवेक्ष्य दृष्ट्वा अहम् उपावर्ते, अहं प्रत्यागमिष्यामि, तावत् कालं यावत् वाजिनः आर्द्रपृष्ठाः क्रियन्ताम्। वाजिनः आर्द्रपृष्ठाः क्रियन्तां स्नातव्याः। वाजिनः अश्वान् स्नपयतु, अश्वानां स्नानं भवतु इति। आर्द्रपृष्ठाः इत्युक्ते आर्द्रं पृष्ठं येषां पृष्ठभागः आर्द्रं स्यात् इत्युक्ते स्नानमिति तात्पर्यम्। आर्द्रपृष्ठाः क्रियन्तां, शरीरस्योपरि जलक्षेपं करोतु इति अभिप्रायः। स्नानम् इति तात्पर्यं। तर्हि अश्वान् स्नपयतु इति सूचितवान्। सूतः तथा इति निष्क्रान्तः। राजा इदानीम् आश्रमं प्रविशति। परिक्रम्य अवलोक्य च आश्रम प्रवेशकाले सः परितः, आश्रमं परितः विद्यमान वन्यराजिं पश्यति। इदम् आश्रमद्वारं यावत् प्रविशामि इति प्रविश्य आश्रमद्वारं पश्यन् तत्र प्रविशति। प्रवेशकाले तस्य निमित्तमपि, शुभनिमित्तमपि जायते। शान्तमिदम् आश्रमपदं स्फुरति च बाहुः कुतः फलम् इहास्य, अथवा भवितव्यानां द्वाराणि भवन्ति सर्वत्र। शान्तम् इदम् आश्रमपदं स्फुरति च बाहुः कुतः फलम् इह अस्य, अथवा भवितव्यानां द्वाराणि भवन्ति सर्वत्र। निमित्तं सूचयति। आश्रमप्रवेशकाले निमित्तं किं तत्? एकम् इदम् आश्रमपदं शान्तम्, बाहुः च स्फुरति, इह अस्य कुतः फलम्, इह अस्य फलं कुतः, अथवा भवितव्यानां द्वाराणि सर्वत्र भवन्ति इति अन्वयः। इदम् आश्रमपदं शान्तम्, बाहुः च स्फुरति, इह अस्य फलं कुतः, अथवा इह कुतः अस्य फलम्, अथवा भवितव्यानां
द्वाराणि सर्वत्र भवन्ति। इदानीम् अन्वयार्थः अवलोकनीयः। इदम् आश्रमपदं शान्तम्, इदं शान्तम् आश्रमपदम् अथवा आश्रमपदं शान्तम्। आश्रमपदं नाम आश्रमप्रदेशः इत्यर्थः। आश्रमप्रदेशः शान्तः। शान्तः इत्युक्ते शमप्रधानाः तपोधनाः यत्र वर्तन्ते, शमप्रधानैः तपोधनैः युक्तं शान्तमित्युक्ते। शान्तमित्युक्ते किं? शमप्रधानैः तपोधनैः युक्तम् इदम् आश्रमपदं। शान्तम् इति शब्दस्य सः अर्थः। किञ्च बाहुः च स्फुरति। बाहुः भुजः स्फुरति, स्फुरति कंपते, बाहुः कंपते। बाहुकम्पनं निमित्तम्। निमित्तमिति उच्यते खलु। अङ्गस्फुरणं, नेत्रस्फुरणं, बाहुस्फुरणम्। अङ्गलक्षणे ज्योतिर्विदः वदन्ति शुभनिमित्तानि अशुभनिमित्तानि इति वदन्ति। तत्र केषाञ्चन अङ्गानां स्फुरणे शुभनिमित्तं, शुभं भाविनं शुभं सूचयति इदम् अङ्गस्फुरणं। प्रकृते दक्षिणबाहोः स्फुरणं राज्ञः जायमानः अस्ति। दक्षिणबाहोः स्फुरणं स्त्रीप्राप्तिं सूचयति इति अङ्गलक्षणविदः वदन्ति। ज्योतिर्विदः अङ्गलक्षणविदः दक्षिणबाहुस्फुरणस्य फलं किं वदन्ति? स्त्रीप्राप्तिः इति वदन्ति। राज्ञः दक्षिणबाहुः स्फुरति, कंपते, चिन्तयति इह अस्य फलं कुतः? इह आश्रमप्रदेशे अस्य बाहुस्फुरणस्य फलं कुतः? अथवा अस्मिन् आश्रमप्रदेशे कुतः अस्य फलं? कुतः नाम कस्मात्? आश्रमप्रदेशे स्त्रीप्राप्तिः इति तु न सम्भवति। तपोधनानामेव स्थानं भवति। किन्तु आश्रमपदप्रवेशवेलायां मम दक्षिणबाहुः स्फुरति। आश्रमप्रदेशे तु अस्य फलं मया नानुमीयते, फलं प्राप्यते इति मया न सम्भाव्यते। अथवा प्रकारान्तरेण चिन्तयति, अथवा भवितव्यानां सर्वत्र द्वाराणि भवन्ति। भवितव्यानां नाम भाविनाम् अर्थानां, प्राप्तव्यानाम् अर्थानां द्वाराणि सर्वत्र भवन्ति। यत्किमपि प्राप्तव्यमिति अस्ति वा तत्र आश्रमप्रदेशः इति कृत्वा न प्राप्तव्यं न भवति इति न, भवितव्यानां भाव्यर्थानां द्वाराणि अवसराः इत्यर्थः। अवसराः सर्वत्र भवन्ति। आश्रमप्रदेशे दक्षिणबाहुस्फुरणेन स्त्रीप्राप्तिः न भवति इति नियमः नास्ति। आश्रमप्रदेशो वा भवतु, यदि यद् भवितव्यम् अथवा यत्किमपि प्राप्तव्यमस्ति तस्य अवसराः सर्वत्र भवन्ति इति ज्ञातं वा? तत्र अथवा भवितव्यानां द्वाराणि भवन्ति सर्वत्र इति वाक्यम् अंडर्लैन् कर्तव्यं। सन्दर्भार्थं पृच्छन्ति, व्याख्यानार्थं पृच्छन्ति। अतः शान्तम्, इदानीं पदानां परिचयः व्याकरणविशेषो वा ज्ञातव्यः। शान्तम् इत्युक्ते शमप्रधानसत्त्वैः युक्तम् इत्यर्थः। शान्तम् शमः इत्युक्ते एकः चित्तस्य निर्वेदरूपः भावः। निर्वेदभावः इत्युक्ते जगत् असारः, असारं जगन्मन्यमानाः
पर जगन्मिथ्या ब्रह्मसत्यं जगन्मिथ्या इति यः भावः चित्तभावः भवति तस्य शमः इत्युच्यते। जगन्मिथ्यालम्बनकः चित्तवृत्तिविशेषः। मिथ्यालम्बनकः चित्तवृत्तिविशेषः शमः इति उच्यते। चित्तवृत्तिविशेषः एव भावः खलु। अनेके भावाः चित्ते जायन्ते। ग्लानिः, शङ्का, असूया एतादृशाः अनेके भावाः चित्ते जायन्ते। तद्वत् शमः अपि चित्तस्य एकः भावः। सर्वस्यापि भावस्य उत्पत्तौ किञ्चित् निमित्तम् अपेक्षते। ग्लानिः इति एकः भावः कदा भवति? यदा बन्धूनां क्लेशः भवति, बान्धवानां क्लेशः जातः, अघटितघटना जाता, तदा चित्ते ग्लानिः जायते। शङ्का भवति, द्वयोः पदार्थयोः स्पष्टज्ञानं न भवति, अथवा एतस्य पाठस्य सम्यक् अवगमनं न भवति, कः अर्थः इति शङ्का भवति। असूया भवति, एवं नानाविधहर्षः, नानाविधाः भावाः चित्ते जायन्ते। शमः अपि तथैव जायते। कदा जायते? इदं जगत् असारं क्षणिकम्, अत्र जगति एव वयं अथवा जगतः यद्यत् प्राप्यते तदेव परमं सुखम् इति मन्यामहे चेत् अन्ततो गत्वा एकस्मिन् दिने तथा यः मनुते सोऽपि मरणं प्राप्नोति, तर्हि इदं जगदेव नश्वरं मिथ्या, अथवा लौकिकैः पदार्थैः सुखजनकैः लौकिकसुखजनकैः पदार्थैः शाश्वतिकं सुखं न लभ्यते इति विवेकः अस्ति खलु, सः शमः इत्युच्यते। लौकिकसुखजनकाः पदार्थाः सुन्दरं भवनं, यानं, पुनः सर्वविध भोजनं, सर्वोऽपि पदार्थः लौकिकसुखं जनयति, किन्तु इदं सुखं न शाश्वतिकम्। इदं सुखं कदाचित् सुखं भवति, कदाचित् तदेव दुःखं जनयति। मधुरखण्डः, रसगुल्ला सुखजनकम्, अधिकं स्वीक्रियते चेत् दुःखजनकं भवति खलु। पुनः सर्वस्यापि सुखजनकम् इति वक्तुं न शक्यते। अस्य सुखजनकं तस्य शुगर् कम्प्लेण्ट्, तस्य दुःखजनकमेव भवति। एवं देशभेदेन, कालभेदेन, वयोभेदेन, अवस्थाभेदेन किं भवति? एक एव पदार्थः सुखजनकः दुःखजनकोऽपि भवति। अतः लौकिकः पदार्थः नियमेन सर्वदा सर्वस्यापि सुखजनकः इति वक्तुं न शक्यते इति कृत्वा जगतः सुखजनकस्य पदार्थस्य अनित्यत्वम्। एवञ्च सुखजनकपदार्थस्य अनित्यत्वं चेत् सुखस्यापि तज्जन्यस्य सुखस्यापि अनित्यत्वमेव इति ज्ञानं प्राप्य तावता सुखजनकानां पदार्थानां तज्जन्यसुखस्य च पुनः तादृशपदार्थोपेत जगतः एव अनित्यत्वं मिथ्यात्वम् इति ज्ञानमेव किमित्युच्यते? शमः इति उच्यते। आश्रमवासिनाम् एतादृशः भावः भवति। आश्रमप्रदेशे विद्यमानाः शमप्रधानाः भवन्ति। तेषां शमः एव प्रधानः भावः भवति। अत्र आश्रमं शान्तम् इत्युक्ते तादृशशमप्रधानैः तपोधनैः युक्तम् इत्यभिप्रायः। यदि शमभावः तेषां नास्ति, परस्परं कोलाहलं कुर्वाणाः, किमपि खादन्तः नृत्यन्तः भवन्ति, लौकिकव्यापारे संलग्नाः भवन्ति इत्यर्थः।
तदा तु आश्रमप्रदेशः शान्तः इति वक्तुं न शक्यते। किन्तु दुष्यन्तः आश्रमपदं प्रविशति, अत्यन्तं नीरवभावः, निश्शब्दता, दिव्यानुभूति होती है इति वदामः खलु। प्रवेश करते करते एक दिव्यानुभूति हो जाती है इति वदामः। कोऽभिप्रायः तथा तपोधनानां स्थितिः अस्ति इत्यर्थः। अत्र एषः प्रवेशवेलायामेव तादृशम् अनुभवं प्राप्तवान्। इदम् आश्रमप्रदेशं शान्तम्, आश्रमपदं शान्तम्, स्फुरति, स्फुरकम्पने स्फुरति, स्फुरति स्फुरतः स्फुरन्ति इति। बाहुः भुजः इत्यर्थः, उकारान्तः पुल्लिङ्गः। दक्षिणबाहुः इति अवगन्तव्यं। पुरुषाणां दक्षिण अङ्गानि, स्त्रीणां वामाङ्गानि स्फुरन्ति चेत् शुभनिमित्तं। तदेव व्यत्यस्तं भवति चेत् अशुभनिमित्तम्। इत्युक्ते पुरुषाणां वामाङ्गानि, स्त्रीणां दक्षिणाङ्गानि स्फुरन्ति चेत् अशुभनिमित्तम् इति निमित्तज्ञाः वदन्ति। कुतः अव्ययं, कस्मादित्यर्थे। फलम् इह, इह इत्युक्ते अत्र आश्रमप्रदेशे इत्यर्थः। अस्य, अस्य नाम स्फुरणस्य, बाहुस्फुरणस्य। अथवा अव्ययं भवितव्यानां, भवितव्यानां नाम भवितव्यानाम् अर्थानां, भवितव्याः अर्थाः, भवितव्याः तव्यप्रत्ययः, अवश्यं भाव्याः इत्यर्थः। भवितव्याः इत्युक्ते अवश्यभाव्याः। तर्हि अवश्यभाव्यानाम् अर्थानां द्वाराणि, द्वारं द्वारे द्वाराणि। द्वारम् इत्युक्ते अत्र अवसरः इत्यर्थः। अवसरः, द्वारम् इत्युक्ते दर्वाजा, दर्वाजा इति वाच्यार्थः न स्वीकरणीयः, अवसरः इत्यर्थः। द्वारं यथा प्रवेशस्य अवसरं कल्पयति, तथा शुभ स्फुरणस्य, अङ्गस्फुरणस्य फलं आश्रमप्रदेशे न लभ्यते इति नास्ति। अवश्यं तत् फलं भवति चेत् कुत्रापि भवति, आश्रमप्रदेशेपि भवति इत्यभिप्राये अवसरः इत्यर्थः स्वीकरणीयः। भवन्ति सर्वत्र। नेपथ्ये इत इतः सख्यौ, राजा आश्रमपदं प्रविशति, नेपथ्ये श्रूयते इतः इतः सख्यौ। राजा कर्णं दत्त्वा अये दक्षिणेन वृक्षवाटिकाम् आलाप इव श्रूयते। वृक्षवाटिकां दक्षिणेन, वृक्षवाटिकायाः दक्षिणभागे किं श्रूयते? आलापः इव श्रूयते। आलापः वार्तालापः। इतः इतः सख्यौ इति शब्दं श्रुतवान्। अरे अत्र वाटिकायां, वाटिका नाम पुष्पोद्यानम्, आश्रमं परितः विद्यमान पुष्पोद्याने, पुष्पोद्यानस्य दक्षिणभागे वार्तालापः श्रूयते। परिक्रम्य अवलोक्य च सः किञ्चित् परावृत्य, परावृत्य नाम परिक्रमणं कृत्वा पृष्ठं तद्देशं पश्यन्, अये एताः तपस्विकन्यकाः स्वप्रमाणानुरूपैः सेचनघटैः बालपादपेभ्यः पयोदातुम् इत एव अभिवर्तन्ते। तत्र पश्यति तिस्रः कन्यकाः, एताः तपस्विकन्यकाः, तपस्विन्यः, तपस्विकन्यकाः स्वप्रमाणानुरूपैः सेचनघटैः, स्वप्रमाणानुरूपैः सेचनघटैः, सेचनघटाः, सेचनघटाः इत्युक्ते जलकुम्भाः,
वाटिकायां विद्यमानेभ्यः वृक्षेभ्यः पयः दातुं जलं दातुं अपेक्षितः जलकुम्भः यः अस्ति सः जलकुम्भः सेचनघटः अवगतं सेचनघटः जलसेचनघटः ते जलसेचनघटाः किं परिमाणकाः स्वप्रमाणानुरूपैः स्वप्रमाणानुरूपाः एताः यावत् प्रमाणवत्यः तत्प्रमाणवन्तः ते घटाः सेचनघटाः इत्युक्ते बृहद्घटाः इति अर्थः स्वीकरणीयः एतावत् बृहद्घटः इति न मन्तव्यम् इत्युक्ते स्वप्रमाणानुरूपेण इत्युक्ते बृहद्घटेन इति अवगतं स्वप्रमाणानुरूपेण इत्युक्ते स्वप्रमाणस्य नाम स्वशरीरस्य अनुरूपैः घटैः तपस्वी कन्यकानाम् अनुरूपः घटः इत्युक्ते कीदृशः भवति तपस्वी कन्यकाः तेषाम् अनुरूपः घटः इत्युक्ते बृहद्घटं स्वीकृत्य आगच्छन्ति वा लघु लघु घटम् एवं गृहीत्वा जलसेकार्थम् आगच्छन्त्यः सन्ति पानीयेन अथवा जलेन पूर्णं कुम्भं श्रोण्यां गृहीत्वा वाटिकां प्रविशन्ति ताः तपस्वी कन्यकाः ताः दृष्ट्वा कथयति एताः तपस्वी कन्यकाः स्वप्रमाणानुरूपैः नाम स्वशरीरानुगुणं स्वशरीरम् एतावदस्ति चेत् लघु इति तत् मैच भवेत् स्वशरीरम् एतावदस्ति बृहत् कुम्भम् एवं कृत्वा एवं न स्वप्रमाणानुरूपैः सेचनघटैः बालपादपेभ्यः बालपादपाः नाम वृक्षकाः इत्युक्ते वृक्षकाः किं वृक्षकाः इत्युक्ते पौधा पादपेभ्यः पयः दातुं पयः अत्र जलमित्यर्थः पयशब्दस्य दुग्धमित्यपि अर्थः अस्ति प्रकरणवशात् अर्थः स्वीकरणीयः अत्र पादपेभ्यः दुग्धं तु न दीयते अतः जलं पयशब्दस्य जलमित्येव स्वीकरणीयं पयः दातुं जलं दातुम् इत एव अभिवर्तन्ते अत्रैव राजानम् अभिमुखीभूय आगच्छन्त्यः सन्ति निपुणं निरूप्य इत्युक्ते सम्यक् अवलोक्य इत्यर्थः राजा सम्यक् अवलोकयति काः आगच्छन्ति एताः काः इति एवं निपुणं निरूप्य सम्यक् दृष्ट्वा अहो आसां दर्शनं मधुरं रमणीयं किमर्थं शुद्धान्तदुर्लभमिदं वपुः आश्रमवासिनो यदि जनस्य दूरीकृताः खलु गुणैः उद्यानलताः वनलताभिः ताः कन्यकाः दृष्ट्वा तासां कन्यकानां सौन्दर्यं च दृष्ट्वा विस्मितो भूत्वा कथयति राजा शुद्धान्तदुर्लभमिदं वपुः शुद्धान्तदुर्लभम् आश्रमप्रदेशस्थकन्यकानाम् इदं वपुः सौन्दर्यं दुर्लभम् एतादृशम् एवमेव शुद्धान्तदुर्लभमिदं वपुः शुद्धान्तदुर्लभम् इत्यस्य किं लिखितम् अन्तःपुर किं लिखितम् अन्तःपुरस्थस्त्रीणामपि प्राप्तुम् अशक्यम् एतादृशं सौन्दर्यं यदि आश्रमवासिनो जनस्य
आश्रमवासिनः स्त्रीजनस्य भवति तर्हि वनलताभिः उद्यानलता गुणैः दूरीकृताः। वनलताभिः वने उत्पन्नाभिः लताभिः उद्यानलताः गुणैः सोत्कृष्टैः गुणैः दूरीकृताः इत्येव वयं मन्यामहे। नावगतं खलु? नावगतम्, अवगम्यते। शुद्धान्तदुर्लभं पदच्छेदम् अन्वयं तत्क्रमेणैव इति अवलोकयामः, अवगम्यते। शुद्धान्तदुर्लभम् इदं वपुः आश्रमवासिनः यदि जनस्य दूरीकृताः खलु गुणैः उद्यानलताः वनलताभिः। अन्वयम् इदं शुद्धान्तदुर्लभं वपुः यदि आश्रमवासिनः जनस्य तर्हि इति अध्यार्तव्यं, तर्हि वनलताभिः उद्यानलताः गुणैः दूरीकृताः खलु। इदं शुद्धान्तदुर्लभं वपुः यदि आश्रमवासिनो जनस्य तर्हि वनलताभिः उद्यानलताः गुणैः दूरीकृताः खलु। अन्वयार्थं पश्यन्तु। इदं शुद्धान्तदुर्लभम्। शुद्धान्तम् इत्युक्ते अन्तःपुरम्। अन्तःपुरम् इत्यस्य राज्ञीनाम् अथवा राजसम्बन्धिनीनां स्त्रीणाम् आवासः अन्तःपुरम् इति कथ्यते। शुद्धान्ते दुर्लभम्, अन्तःपुरेऽपि दुर्लभम् इदं वपुः। वपुः सौन्दर्यं, कान्त्यतिशयितसौन्दर्यं। यदि आश्रमवासिनो जनस्य आश्रमप्रदेशस्थस्य स्त्रीजनस्य भवति तर्हि वनलताभिः वने उत्पन्नाभिः लताभिः उद्यानलताः उद्याने प्रवर्धिताः लताः निश्चयेन गुणैः दूरीकृताः तिरस्कृताः पराभूताः इत्यर्थः। किं तात्पर्यम्? आगच्छन्त्यः कन्यकाः दृष्ट्वा कथयति, तासां सौन्दर्यं दृष्ट्वा, अरे तपोवने विद्यमानाः इमाः कन्यकाः, एतासां कन्यकानां सौन्दर्यम् अन्यादृशमस्ति। अन्तःपुरे विद्यमानानां स्त्रीणाम् अपि सौन्दर्यं तिरस्करोति इदं सौन्दर्यम्। एतादृशं सौन्दर्यं तत्र दुर्लभमेव। तदा आश्चर्यमनुभवति। वस्तुतः सौन्दर्यः अन्तःपुरेषु भवन्ति। कुतः तासां तत्र सौख्यम्, अन्नपानादि भोजनादि सर्वविधसौख्यमस्ति इति कृत्वा तत्र किमपि किञ्चिदपि क्लेशकरं कार्यं न वर्तते इति कृत्वा तेषां किं भवति, सौन्दर्यं रक्षितं भवति। आश्रमवासिनीनां तथा वा, ते तपसा संलग्नाः भवन्ति। ते ताः तपःकर्मणि एव निरताः। तपः कष्टं कर्म। उषःकाले उत्थाय स्नात्वा शीतजलेन अधिकं कालं तपः चरित्वा शरीरं श्रान्तं भवति। निरन्तरम् एवं तपसः आचरणेन पुनः आहारक्रिया अपि अल्पा भवति। अल्पाहारक्रियया अधिकतपःक्रियया च शरीरं कृशं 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 भवति दिने दिने। तथा सति आश्रमवासिनः आश्रमवासिन्यः वा
सौन्दर्येण अपकृष्टाः एव भवन्ति। किन्तु अत्र व्यत्यस्तं पश्यति राजा, अरे अन्तःप्रवासिनीनाम् अपेक्षया एताः सुन्दर्यः वर्तन्ते, इदम् आश्चर्यं। तर्हि सः एकं किं वाक्यान्तरेण तत् समर्थयति, किं वने वर्धमानाः, वने वृद्धाः, स्वातन्त्र्येण वने वृद्धाः लताः भवन्ति खलु, वनलताः। वनलताः उद्याने विद्यमानानां लतानां सौन्दर्येण पराभवं कृतवत्यः इति एकं दृष्टान्तम् उक्तवान्। उत्तरार्धे दृष्टान्तः एव किमस्ति, उद्याने लताः सन्ति, वने लताः सन्ति। काः लताः सम्यक् पुष्टिं प्राप्नुवन्ति वदन्तु? वस्तुतः उद्यानलताः खलु। उद्याने किं क्रियते, तस्य पोषणं क्रियते, पादपानां लतानां पोषणं क्रियते, अपेक्षित मृज्जलादि विनियोगेन पोषणं क्रियते। अतः पुष्टिं प्राप्नुवन्ति तत्रत्य लताः। किन्तु वने लताः भवन्ति, तासां तथा पोषणं केनापि न क्रियते, नैसर्गिकमेव पोषणं। यदि एतयोः द्वयोः लतयोः परिशीलनं क्रियते, आश्रमवासिनः वनवासिनीनां लतानाम् अपेक्षया उद्यानलताः पुष्टिङ्गताः भवन्ति वस्तुतः। किन्तु अत्र वैपरीत्यम्, आश्रमवासिन्यः एताः अन्तःप्रवासिनीनाम् अपेक्षया सौन्दर्येण अधिकतराः दृश्यन्ते। कथमित्युक्ते, उद्यानलतापेक्षया वनलता अधिक सौन्दर्यवती अथवा अधिकं पुष्टिङ्गता इव। वस्तुतः उद्यानलतापेक्षया वनलता तथा सुन्दरी न भवति वा? यतोहि पोषणं तस्य स्वाभाविकं पोषणम्। अनेन किं ज्ञातव्यं, स्वाभाविकपोषणेन पुष्टिः अधिका इत्यपि सूचिता। वनलताः स्वाभाविकपोषणेन अधिकं पुष्टिं वस्तुतः न गच्छन्ति, पोषणेनैव उद्यानलताः अधिकं पुष्टिं गच्छन्ति इति सामान्यतया प्रतीतिः। किन्तु कदाचित् एवमपि वैपरीत्यं सम्भवति इति दृष्टान्तेन अवगन्तव्यम्। दृष्टान्तेन किम् अवगन्तव्यम्? दृष्टान्ते सामान्यप्रतीतिः एवमस्ति, पोषिताः लताः सम्यक् परिपोषं प्राप्नुवन्ति, तथा अपोषिताः लताः वने विद्यमानाः तथा पोषणं न प्राप्नुवन्ति, अतः परिपुष्टिः तत्र न लक्ष्यते इति सामान्यप्रतीतिः। किन्तु अत्र अपवादः वर्तते इति अवगन्तव्यम्। उद्यानलतापेक्षया वनलताः अपि परिपोषं गच्छन्ति इति दृष्टान्तम् अवगत्य पुनः अत्र आगन्तव्यं, राज्ञां सन्निधाने अन्तःपुरे विद्यमानाः एव सुन्दर्यः भवन्ति इति न, तद्व्यत्यस्ततया अपि सौन्दर्यं लक्ष्यते अन्यत्र तपोधनस्त्रीषु इति वस्तुस्थितिः खलु। इदानीं प्रमाणं प्राप्तम्। अतः सामान्यप्रतीतिः एका भवति, तदपवादेन अत्र राज्ञा एवं दृष्टं। लोकेपि एवमेव खलु। लोके अस्माकं भावः एवं भवति, केचन बालकाः महानगरेषु उन्नतभवनेषु आधुनिकधारायाम् अधिकधनव्ययद्वारा शिक्ष्यन्ते। तर्हि ते एव बालकाः सर्वसमर्थाः, देशस्य अग्रनेतारः इति जनानां दृढेयान् विश्वासः भवति। तत्
समकाले एव ग्रामे बालकाः तथा लघुगृहेषु सामान्यशिक्षणद्वारा शिक्षिताः भवन्ति। तर्हि अनयोर्मध्ये सम्यक् शिक्षिताः महानगरेषु विद्यमानाः बालकाः ग्रामे विद्यमानशालायां पठन्तः बालकाः तथा न शिक्षिताः भवन्ति इति अस्ति खलु सामान्यः तर्कः अयं। किन्तु अयं तर्कः कदाचित् बाधितः भवति खलु, अस्यापि अपवादः भवति। अब्दुल् कलां कुत्र पठितवान्? एवं महात्मानः केचन संवृत्ताः सामान्यशिक्षणेन शिक्षिताः इति अपवादं पश्यामः। अत्रापि अपवादः दृष्टः। कल्याण अवगतवान् वा? शुद्धान्तदुर्लभमिदं वपुः। शुद्धान्तदुर्लभं नाम अन्तःपुरदुर्लभम्, अन्तःपुरेऽपि दुर्लभम् इदं वपुः। वपुः वपुशब्दस्य शरीरं कान्तिः सौन्दर्यम् इति नानार्थाः। अत्र सौन्दर्यं वपुः वपुषि वपुंषि सकारान्त नपुंसकलिङ्गः वपुश्शब्दः। वपुः वपुषि वपुंषि इति शब्दः चलति। आश्रमवासिनः आश्रमे वासः शीलं येषां ते आश्रमवासिनः सर्वदा आश्रमे एव वसन्ति। वनौकसाः वनम् एव ओकः गृहं येषां ते वनौकसः। यदि जनस्य दूरीकृताः अदूरं दूरीकृतः अथवा दूरीकृताः दूरीकृताः अभूत तद्भावे च्विः खलु गुणैः उद्यानलताः उद्यानस्य लताः उद्यानलताः। अत्र बहुवचनमस्ति विसर्गलोपः। उद्यानलता वनलताभिः इत्यत्र उद्यानलताः वनलताभिः। वनलताः वनस्य लताः वनलताः ताभिः यावदिमां छायामाश्रित्य प्रतिपालयामि। ताः आगच्छन्त्यः सन्ति यावत् इमां छायामाश्रित्य। छाया इत्युक्ते शाडो। छायाम् आश्रित्य प्रतिपालयामि। तासाम् आगमनं प्रतिपालयामि। प्रतिपालयामि इत्युक्ते प्रतीक्षां करोमि इत्यर्थः। तासाम् आगमनं प्रतीक्षां करोमि। यतोहि मार्गे एषः गच्छन् अस्ति, तेनैव मार्गेण ताः आगच्छन्त्यः सन्ति। एषः किञ्चित् अपवार्य अहं छायायां तासाम् आगमनं प्रतीक्षे इति विलोकयन् स्थितः। ताः विलोकयन् स्थितः राजा। ततः प्रविशति यथोक्तव्यापारः कृता यथा उक्तं तथा ताः तिस्रः। यथोक्तव्यापाराः इत्युक्ते एकं जलकुम्भं गृह्णन्त्यः ताः तिस्रः तपस्विकन्यकाः उद्याने आगच्छन्ति। शकुन्तला इत इतः सख्यौ। इदं वाक्यं पूर्वं दुष्यन्तेन नेपथ्ये श्रुतमासीत् दूरात्। इतः इतः सख्यौ इति इदानीं समीपे श्रूयते। इतः इतः सख्यौ। शकुन्तला स्वसख्यौ कथयति। अरुन्धती अनसूया प्रियं वद। अनसूया प्रियं वद इति द्वे सख्यौ शकुन्तलायाः। अनसूया हला शकुन्तले त्वत्तोऽपि तात काश्यपस्य आश्रमवृक्षकाः प्रियतराः इति तर्कयामि। येन नवमालिका कुसुमपेलवा त्वमपि एतेषाम् आलवालपूरणे नियुक्ता। अनसूया किञ्चित् कुचोद्यं करोति शकुन्तलां प्रति। हला शकुन्तले
त्वत्तः अपि तात काश्यपस्य आश्रमवृक्षकाः एव प्रियतराः इति तर्कयामि। त्वदपेक्षया आश्रमवृक्षकाः एव प्रियतराः तात काश्यपस्य कण्वमहर्षेः प्रियतराः इति तर्कयामि। कण्वमहर्षेः त्वदपेक्षया शकुन्तलापेक्षया अपि आश्रमे विद्यमानाः वृक्षकाः एव प्रियाः इति अहं भावयामि। किमर्थम्? अरे येन नवमालिकाकुसुमपेलवा त्वमपि एतेषाम् आलवालपूरणे नियुक्ता। नवमालिकाकुसुमपेलवा त्वं, नवमालिका पुष्पं भवति, नूतनमालिकायां यत् पुष्पं भवति अत्यन्तं कोमलं भवति, सुकुमारं भवति। तत् कुसुमं तद्वत् सुकुमारवती त्वं। सुकुमारवती इत्युक्ते कोमला इत्यर्थः। सुकुमारवती त्वं कोमला, तादृशसुकोमला त्वम् अत्र एतादृश वृक्षाणाम् आलवालपूरणे नियुक्ता। किम् एतत् वैसादृश्यमस्ति, सादृश्यं नास्ति। कोमलायाः भवत्याः एतादृशजलसेचनकार्यं युज्यते वा? भवत्याः पिता नाम कण्वमहर्षिः भवतीम् एतादृशकार्ये नियोजयति, एतत्तु न समीचीनम्। अत्र जलसेचनं करणीयं, महान् श्रमः भवति इति कुचोद्यं करोति। सखीनां मध्ये एवं सम्भाषणं प्रचलति। नियुक्ता, अवगतं वा? तर्कयामि, तर्क इत्युक्ते तर्कयति, तर्कयतः, तर्कयन्ति, तर्कयामि, तर्कभाषायाम् इति धातुः। तर्कयति, तर्कभाषायां वितर्के च इति धातुः। भाषायां वितर्के च, अत्र वितर्कः अर्थः। वितर्कः इत्युक्ते ऊहा, संभावना। तर्कयामि इत्युक्ते संभावयामि, ऊहे अहम् इति। शकुन्तला, न केवलं तातनियोगः एव अस्ति मे सोदरस्नेहः एतेषु। केवलं तातः माम् एतत् कार्यकर्मणि नियुक्तवान् इति कृत्वा मया कार्यमिदं क्रियते इति न चिन्तया। एतेषु पादपेषु मम सोदरस्नेहः अस्ति, सोदरभावः अस्ति इति वृक्षसेचनं रूपयति। वृक्षसेचनं जलेन वृक्षं सिञ्चन्ति एवं कथितवती। राजा आत्मगतं, कथम् इयं सा कण्वदुहिता, असाधुदर्शी खलु तत्र भवान् काश्यपः, यः इमाम् आश्रमधर्मे नियुक्ते। शकुन्तलाम् अवलोक्य, अरे कथम् इयं सा कण्वदुहिता, एषा कण्वस्य पुत्री, सा कण्वदुहिता। सा इत्युक्ते शकुन्तला। पूर्वं वैखानसः उक्तवान् खलु, तातकाश्यपः इदानीं सोमतीर्थं गतः, अतिथिसत्काराय शकुन्तलां नियुक्तवान् इति कृतवान्। सा एव वा? तर्हि असाधुदर्शी। असाधुदर्शी इत्युक्ते साधु पश्यति इति, साधुदर्शनं शीलम् अस्य इति साधुदर्शी, न साधुदर्शी असाधुदर्शी, अविवेकी इत्यर्थः। शकुन्तलां एतादृशकर्मणि नियुक्तवान्, आश्रमधर्मे नियुक्तवान्, आश्रमसेवायाम् एतादृशीं शकुन्तलां नियुक्तवान्। तर्हि तातकाश्यपः, तत्र भवान् काश्यपः असाधुदर्शी, एवं तेन न करणीयम् इति। तत्र भवान् इति पूज्यार्थे, एकमेव पदं पूज्यार्थे। तत्र भवान् काश्यपः, अत्र भवान् काश्यपः। समीपे वर्तते चेत् अत्र भवान्। अत्र भवान् इत्युक्ते कोऽर्थः? पूज्यः इत्यर्थः। तत्र भवान् इत्युक्ते पूज्यः इत्यर्थः। पूज्यार्थे प्राचीनप्रयोगः अत्र भवान् तत्र भवान्
इति। बहुवचनप्रयोगः प्राचीनवाङ्मये अत्यन्तं विरलः बहुवचनप्रयोगः। एकस्मिन् बहुवचनप्रयोगः आदरार्थे गौरवार्थे इदानीं प्रादेशिकभाषाप्रभावेण भवति। ये भवन्तः आगच्छन्तु इति। कति सन्ति? एक एव अस्ति, भवन्तः आगच्छन्तु इति। प्रादेशिकभाषाप्रभावेण एवम् अधुना व्यवहारः भवति। किन्तु यदि रामायणादि प्राचीनवाङ्मय अवलोकनं कुर्मः, तत्र एकः चेत् एकवचनं, भगवान् वसिष्ठः, तत्र भवान् काश्यपः, एवं प्रयोगः। तर्हि गौरवं नष्टं भो, गौरवं कथं? तत्र भवान् इति पदं गौरवं सूचयति। भगवान् वसिष्ठः इति भगवत्शब्दः गौरवसूचकः इति प्राचीनप्रयोगाः अवलोक्यन्ते। बहुषु बहुवचनं, बहवः सन्ति, बहुवचनम् एवम् अस्ति क्रमः। किन्तु एवं व्यत्यासः आधुनिकव्यवहारे अवलोक्यते, सः अन्यः विषयः। तत्र भवान् काश्यपः यः इमाम् आश्रमधर्मे नियुङ्क्ते इदं किलाव्याजमनोहरं वपुस्तपः क्षमं साधयितुं य इच्छति ध्रुवं स नीलोत्पलपत्रधारया समिल्लतां छेत्तुं ऋषिर्व्यवस्यति। इदं किल अव्याजमनोहरं वपुः तपः क्षमं साधयितुं यः इच्छति ध्रुवं सः नीलोत्पलपत्रधारया समिल्लतां छेत्तुं ऋषिः व्यवस्यति। इदं किल अव्याजमनोहरं वपुः तपः क्षमं साधयितुं यः इच्छति ध्रुवं सः नीलोत्पलपत्रधारया समिल्लतां छेत्तुं ऋषिः व्यवस्यति। अन्वयमवलोकयन्तु। इदम् अव्याजमनोहरं वपुः तपः क्षमं साधयितुं यः इच्छति सः ऋषिः ध्रुवं नीलोत्पलपत्रधारया समिल्लतां छेत्तुं व्यवस्यति। पुनः इदम् अव्याजमनोहरं वपुः तपः क्षमं साधयितुं यः इच्छति ध्रुवं सः ऋषिः अथवा सः ऋषिः ध्रुवं नीलोत्पलपत्रधारया समिल्लतां छेत्तुं व्यवस्यति। इदम् अव्याजमनोहरं वपुः। अव्याजमनोहरं निमित्तराहित्येन सुन्दरम् अनिमित्तकसुन्दरम्। सौन्दर्यानयने लेपनादि किमपि निमित्तं न, निमित्तं विना। अव्याजमनोहरं वपुः। अव्याज व्याजं निमित्तम्, अव्याजम् अनिमित्तं। तर्हि अनिमित्त मनोहरं रमणीयं वपुः शरीरं तपः क्षमं साधयितुं तपः आचरणयोग्यं कर्तुं तपः क्षमं तपसि क्षमं साधयितुं किं शरीरं तपः क्षमं साधयितुं यः इच्छति यः ऋषिः कण्वः इच्छति वाञ्छति सः ऋषिः ध्रुवं निश्चयेन नीलोत्पलपत्रधारया। नीलोत्पलं कृष्णकमलं रात्रौ विकसनशीलं चन्द्रोदये सति नीलोत्पलं। नीलोत्पलपत्रधारया नीलोत्पलस्य दलं
दलस्य धाराभागः नीलोत्पलस्य दलस्य धारया समिल्लतां समित् भवति यज्ञार्थम् उपयुज्यमान समिल्लतां कठोरां दृढां छेत्तुं कर्तयितुं व्यवस्यति उद्युङ्क्ते। पुनः इदम् अव्याजमनोहरं वपुः निमित्तेन विनापि रमणीयं शरीरं तपः क्षमं साधयितुं कठोरतर तपः कर्म साधयितुं योग्यं कर्तुं यः तात काश्यपः इच्छति सः ऋषिः ध्रुवं निश्चयेन नीलोत्पलपत्रधारया नीलोत्पलस्य अथवा कृष्णकमलस्य पत्रधारया दलं पत्रदलं कमलदलं भवति खलु तत् दलधारया समिल्लतां समिधार्थम् उपयुज्यमानलतायाः छेदनं कर्तुं व्यवस्यति उद्युङ्क्ते इति। अरे शकुन्तलायाः दर्शनेन एषः तर्कयति एवम् आश्रमे स्थातुम् आश्रमधर्मम् आचरितुम् इयं योग्या एतस्याः शरीरलावण्यम् अङ्गसौन्दर्यं यदि परिशील्यते आश्रमे स्थातुम् औचित्यं न दृश्यते। आश्रमे किमर्थम् आश्रमे उष्यते? तपः आचरणीयं भवति। तपसः आचरणं पूर्वोक्तरीत्या कठिनं कर्म। एषः काश्यपः विचारम् अकृत्वा शकुन्तलां तपःकर्मणि नियोजितवान्। किमर्थं विचारं न कृतवान् इत्युक्ते पश्यतु अव्याजमनोहरं वपुः किमपि अलङ्कारादिकमेव नास्ति। अङ्गरागादिकं मेकप् अङ्गरागादिकं न कृतं तथापि मनोहरं वपुः रमणीयम् इदं शरीरम् एतादृशशकुन्तलां किं कृतवान्? आश्रमधर्मे नियोजितवान्। तर्हि आश्रमधर्मे नियोजनेन तस्याः अव्याजमनोहरं वपुः व्यर्थं खलु। तत्तु कठिनतरकर्मणि नियोजितवान्। सुकुमाराणां तथा कार्यकरणं शक्यते वा? यदनुरूपं कार्यं भवति तत् शक्यते। अत्यन्तं दुर्बलः अस्ति, पैल्वान् आगतः, तं ताडयतु इति वक्तुं शक्यते वा? दुर्बलः एकः अस्ति, सम्यक् ताडयतु भो, पैल्वान् आगतः अस्ति, मुष्टियुद्धं करोतु इति प्रेषयति चेत् अहं प्रेषयामि। तर्हि भवान् मां किं वदति? खलु असाधुदर्शी खलु एषः इति वदति मां। साधुतरं न पश्यति एषः, किञ्चित् अनुरूपता अपेक्षते खलु, आनुरूप्यं। तद्वज्जातमत्र किमस्ति? नीलोत्पलं स्वीकृत्य, नीलोत्पलपत्रं स्वीकृत्य समिधः कर्तनं, यज्ञार्थं समिध अपेक्षते, समिधः कर्तनं नीलोत्पलेन कर्तुम् उद्युक्तः एषः। युज्यते वा एतत्? नीलोत्पलपत्रस्थाने शकुन्तला वर्तते,
समित् लता स्थाने शकुन्तलायाः आश्रमकार्याणि तपः वर्तते। अतः अत्यन्तम् असामञ्जस्यमस्ति। शकुन्तलायाः अङ्गलावण्यं पुनः तद्वारा कार्यमाण तपःकर्म अनयोः असामञ्जस्यम् असादृश्यं वैसादृश्यमस्ति इति अस्मिन् श्लोके निरूपितवान्। भवतु पादपान्तरितः एव विस्रब्धं तावदेनां पश्यामि। सः अनिमिषो भूत्वा इतस्ततः अपश्यन् तामेव अहं पश्यामि। पादपान्तर्हितः पादपेन वृक्षेण अन्तर्हितः नाम आच्छादितः सन् एनां शकुन्तलां पश्यामि इति तथा करोति। ज्ञातं वा? इदं किल अव्याज, इदम् इति शब्दं जानन्ति। अव्याजमनोहरम्, अव्याजेन मनोहरम्, अव्याजमनोहरम्। वपुः इत्यस्य विशेषणं तपः क्षमं, तपसः क्षमं, तपः क्षमं साधयितुं यः इच्छति। इषु इच्छायामिति धातु इच्छति ध्रुवं निश्चयेन इति अर्थे अव्ययम्। सः नीलोत्पलपत्रधारया, नीलोत्पलस्य पत्रधारा, नीलोत्पलपत्रधारा तया समिल्लतां, समिधः लता, समिल्लता, समित् लता, समिल्लता, तोर्ली, समिल्लतां छेत्तुं नाशयितुम् इत्यर्थः। छिदिर् विदारणे तुमुन् प्रत्ययः, छिदिर् द्वैधीकरणे खलु, बिदिर्विदारणे छिदिर्द्वैधीकरणे, छिदिर्द्वैधीकरणे इति धातोः तुमुन् प्रत्ययान्तरूपं छेत्तुं। ऋषिः व्यवस्थयति उद्युङ्क्ते इत्यर्थः। व्यवस्थयति शो अन्तःकर्मणि धातु, शो अन्तःकर्मणि व्यवस्थयति। स्यति, स्यतः स्यन्ति, वि अव उपसर्गद्वयपूर्वकात् शो अन्तःकर्मणि इति धातोः लटि प्रथमपुरुषे एकवचनं। वि अव उपसर्गद्वयपूर्वकात् स्यति, स्यतः स्यन्ति, व्यवस्यति, व्यवस्यतः व्यवस्यन्ति। ज्ञातं वा? निदर्शनालङ्कारः अस्ति अत्र। निदर्शनालङ्कारः नाम वित् एक्साम्पल्। अव्याजमनोहरं वपुः सः तपःक्षमं साधयितुम् इच्छति इति वाक्यं नीलोत्पलपत्रधारया समिल्लतां छेत्तुं व्यवस्थयति इत्यनेन दृष्टान्तेन अथवा निदर्शनेन उक्तवान्। अतः निदर्शनालङ्कारः। वाक्यार्थयोः सदृशयोः ऐक्यारोपो निदर्शनम्। द्वयोः वाक्यार्थयोः सदृशयोः वाक्यार्थयोः ऐक्यारोपः, समानरूपत्वेन प्रतिपादनं निदर्शनालङ्कारः। प्रथमवाक्यार्थतुल्यः द्वितीयवाक्यार्थः उपन्यस्तः। अतः अत्र निदर्शनालङ्कारः इत्यवगन्तव्यम्। अस्तु, महान् समयः अद्य स्वीकृतः। शुभवरद भाषा संस्कृतम्, भुवन भाषा संस्कृतम्, भवन भाषा संस्कृतम्। भरत भुवि परिलसित काव्य मनोज्ञ भाषा